नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डम् चतुर्थः सर्गः। विराधनिकननम्। ह्रियमाणौ तु तौ दृष्ट्वा वैदेही रामलक्ष्मणौ उच्चैस्वरेण चुक्रोश प्रगृह्य सुभुजाभुजौ। एष दाशरथी रामः सत्यवान् शीलवान् चुषिकी रक्षसा रौद्ररूपेण ह्रियते सह लक्ष्मणः। मां वृका भक्षयिष्यन्ति शार्दूलाद्वीपिनस्तथा मां हरो सृज्य काकुस्थौ नमस्ते राक्षसोत्तम। तस्यात्तद्वचनं श्रुत्वा वैदेह्या रामलक्ष्मणौ वेगं प्रचक्रतुर्वीरौ वदे तस्य दुरात्मनः। तस्य रौद्रस्य सौमित्रिः बाहुं सव्यं बभञ्चः। रामस्तु दक्षिणं बाहुं तरसा तस्य रक्षसः। सभग्नबाहुसंविघ्नः निष्पपादाशु राक्षसः धरण्यामेकसङ्काशः वज्रभिन्न इवाचलः। मुष्टिभिर्जानुभिः पद्भिः सूदयन्तौ तु राक्षसम् उद्यम्योद्यम्य चाप्येनं स्तण्डिले निष्पिपेशतुः। सविद्धो बहुभिर्बाणैः खड्गाभ्यां च परीक्षतः निष्पिष्टो बहुधा भूमौ न ममारस राक्षसः। तं प्रेक्ष्य रामसुभृशम् अवध्यम् अचलोपमम् भयेष्वभयदः श्रीमान् इदं वचनमब्रवीन्। तपसा पुरुषौ व्याघ्र राक्षसोऽयं न शक्यते शस्त्रेण युधि निर्जेतुं राक्षसं निकनावहे। कुञ्जरस्येव रौद्रस्य राक्षसस्यास्य लक्ष्मण वनेऽस्मिन् सुमखश्वभ्रं कन्यतां रौद्रकर्मणः। इत्युक्त्वा लक्ष्मणं रामः प्रदरः कन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान्। तच्छ्रुत्वा राघवेनोक्तं राक्षसप्रश्रितं वचः इदं प्रोवाच काकुस्थं विराधः पुरुषर्षभम्। हतोऽहं पुरुषौ व्याघ्र शक्रतुल्यबलेन वै मया तु पूर्वं त्वं मोहाद् न ज्ञातः पुरुषर्षभ। कौसल्या सुप्रजातात् रामस्त्वं विदितो मया वैदेही च महाभागा लक्ष्मणश्च महायशाः। अभिशापादहं घोरां प्रविष्टो राक्षसीं तनुं तुम्बुरुर्नाम गन्धर्वः शप्तो वैश्रवणेनः। प्रसाद्यमानश्च मया सोऽब्रवीन् मां महायशाः यदा दाशरथी रामः त्वां वदिष्यति संयुगे तदा प्रकृतिमापन्नः भवान् स्वर्गं गमिष्यति इति वैश्रवणो राजा रम्भासक्तं पुराणः। अनुपस्थीयमानो मां संक्रुद्धो व्याजहारः तव प्रासादान्मुक्तोऽहम् अभिशापात् सुदारुणात् भुवनं स्वं गमिष्यामि स्वस्ति वोस्तु परन्तप। इतो वसति धर्मात्मा शरभङ्गः प्रतापवान्। अद्यर्तयो जनेताद महर्षि सूर्यसन्निभः तं क्षिप्रम् अभिगच्छ त्वं स ते श्रेयो विदास्यति। अवटे चापि मां राम प्रक्षिप्य कुशली व्रज रक्षसां गदसत्त्वानां एष धर्म सनातनः। अवटे ये निधीयन्ते तेषां लोका सनातनाः एवमुक्त्वा तु काकुस्थं विराधः शरपीडितः
बभूव स्वर्गतिं प्राप्तः न्यस्तदेहो महाबलः तच्छ्रुत्वा राघवो वाक्यं लक्ष्मणं व्याधिदेशः ततः कनित्रमादाय लक्ष्मणस्वभ्रमुत्तमम् अगणत् पार्श्वतस्तस्य विराधस्य महात्मनः तं मुक्तकण्ठं निष्पिष्य शङ्कुकर्णं महास्वनं विराधं प्राक्षिपश्वभ्रे नदन्तं भैरवस्वनम् तमाहवे निर्जितमाशु विक्रमौ स्थिरावुपौ संयति रामलक्ष्मणौ मुदान्वितौ क्षित्तिपतुर्भयावहं नदन्तमुक्षिप्य बिलेतु राक्षसम् अवध्यतां प्रेक्ष्य महासुरस्य तौ शितेन शस्त्रेण तदा नरर्षभौ समर्थ्य चाद्यर्धविशारदावुभौ बिले विराधस्य वधं प्रचक्रतुः स्वयं विराधेन हि मृत्युमात्मनः प्रसह्य रामेण वधार्थमीप्सितः निवेदितः काननचारिणा स्वयं न मे वधः शस्त्रकृतो भवेदिति तदेव रामेण निशम्य भाषितं कृतामतिस्तस्य बिलप्रवेशने बिलं च रामेण बलेन रक्षसा प्रवेश्यमानेन वनं विनादितं प्रहृष्टरूपा विवराम लक्ष्मणं विराधमुग्रं प्रदरे निकायतं ननन्दतुर्वीतभयौ महावने शिलाभिरन्तर्ददतुच्च राक्षसं ततस्तु तौ कार्मुकखड्गधारिणां निहत्य रक्षः परिगृह्य मैथिलीं विजक्रतुस्तौ मुदितौ महावने दिवि स्थितौ चन्द्रदिवाकराविव। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे विराधनिकननं नाम चतुर्थः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।